तत्त्वं शिवत्वं कल्पितं तु यैः तात्मोपासका शैवे न गच्छन्ति परम शिवम शिवम परम शिवम अविदित्वा परम तत्त्वं शिवम। ये अविदित्वा कल्पना तो केवलं मन बुद्धि अहंकार मायाधः अंतःकरणेभ्यः एव कल्प्यते। कथम ये मायाधः अपर प्रमात्रिणा माया प्रमात्रिणा एव कल्प्यते। ये परम तत्त्वम् अविदित्वा केवलं शिवं मनसा बुद्ध्या एव ये कल्पयन्ति ते आत्मोपासकाः। उपनिषत्सु यथा वर्तते आत्म इत्युपासीत यद्वा तज्जलान् शान्त इत्युपासीत। ये उपासकाः उपासना नाम मनोव्यापार एव तावत् भवति। ये स्वच्छंद तंत्रे लिखितम् अविदित्वा परम तत्त्वं शिवत्वं कल्पितं तु यैः केवलं परम तत्त्वम् अविदित्वा ये केवलं शिवतत्त्वं कल्पयन्ति शिवत्वं कल्पयन्ति ते केवलम् आत्मोपासका एव सन्ति। ते आत्मोपासका शैवे न गच्छन्ति परम शिवम्। अत्र गच्छन्ति परम शिवम् अत्र प्राप्नुवन्ति इति भावः। नाधिगच्छन्ति अधिपूर्वकं वा तेषां परशिवस्य स्वात्मा भेदेन अभ्युपगमः न भवति। एतदेव भङ्ग्यन्तरेण स्फुटयति यदा तु परमाशक्तिः सर्वज्ञादिगुणान्विता आपादादि विकासिन्या निविकास्येत निर्मला तावन्न निर्मलो ह्यात्मा बद्धः शैवे तदुच्यते। यावत् परमाशक्तिः सर्वज्ञादिगुणान्विता सर्वज्ञ नित्य तृप्ति सर्वज्ञ सर्वकर्तृत्व स्वतंत्र स्वातंत्र्यादि या परमाशक्तिः सा पादादि विकासिन्या। अत्र आपादादि विकासिन्या इत्यस्य अर्थः प्रक्रिया दशायां पादांगुष्ठे पादे भवति कालाग्निरुद्रः आदिः तत्र द्वादशान्तपर्यन्तं यदि न विकसति सा निर्मला शक्तिः तावत् न निर्मलो हि आत्मा बद्धः शैवं तदुच्यते। तावत् आत्मा निर्मलः मलवर्जितः आणव मयीय कर्मणादि मलवर्ज्यः आत्मा तावत् न भवति शैव बद्धः। शैव सिद्धान्ते तस्यैव अणोः किं भवति बद्धः इति नाम। यदा एवं न भवति यदा एवं भवति तावत् बद्धः यदि चैवं यदा चैवं तदा शैवे असौ आत्मा जीवन मुक्तेः अनासाद जीवन मुक्तेर अनासाद जीवन मुक्ते अनासादात् बद्धः अनासादात् जीवन मुक्तिः तावत् न भवति। जीवन मुक्तेरभावात् स बद्ध एव उच्यते। यदानीं शक्तिः विकसति तदानीं किं भवति यत्र स्तः पुरुषः सर्वं वेत्यतीतमनागतम्। इन्द्रियाणि अन्तर्मुखीयश्च त्रुटिपातात्मनि आद्योन्मेषस्थितौ लब्ध्वा अवस्थितिर्योगी अतीतानाद अनागतादि सर्वं वेत्ति तत् प्रतिभातुं तत्त्वं शक्तिलक्षणम्। अत्र अतीत अतीतानागत ज्ञानम् इति योगसूत्रे यद् भवति तस्य अत्र प्रसङ्गः नास्ति। त्रुटिपाते यः किं वर्तते यत्र स पुरुषः सर्वं वेति अतीतमनागतम्। त्रुटिपातात्मनि आद्योन्मेषस्थितौ लब्धौ अवस्थितिर्योगी अनागतादि सर्वं वेति तत्प्रतिभात्मं तत्त्वं शक्तिलक्षणम्। अत्र मन्ये अतीतं भवति सृष्टिः अनागतं भवति संहारः तस्य अंतर्वर्ती स्थितिः और निग्रह तिरोधान अनुग्रहश्च यत्र यत्र भवेत् इच्छा ज्ञानं वापि प्रवर्तते न कृत्यं निष्पाद्यं यत् स्वरूपं यस्यास्तादृश्य अकृत्रिमा तादृशी अकृत्रिमा निर्विकल्पा इच्छा ज्ञप्तिः स्फुरत्तात्मका क्रिया। अत्र वेत्ति अर्थ सर्वज्ञत्वादि विपेक्षितः। त्रुटिपाते सर्वज्ञत्व सर्वकर्तृत्व लाभः इति तत्र लिखितं स्वच्छन्दादौ। अतीत अनागतादि सर्वं वेत्ति अर्थात् सर्वं सर्वज्ञः जायते सर्वज्ञः भवति सर्वज्ञत्वं प्राप्नोति।
एवं सर्व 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 इच्छा शक्ति अपेक्षया सर्वकर्तृत्वं सर्वज्ञत्वं यत्र यत्र भवेत् इच्छा ज्ञानं वापि प्रवर्तते। सर्वज्ञत्वं ज्ञानं भवति, ज्ञानजन्या भवेत् इच्छा, इच्छाजन्या क्रिया भवेत्। तो यत्र इच्छा भवति तत्र ज्ञानमपि भवति। क्रिया कृत्यस्वरूपा वा तत्तत्त्वं शक्तिलक्षणं। न कृत्यं निष्पाद्यं स्वरूपं यस्याः तादृक् अकृत्रिमा तादृशी अकृत्रिमा निर्विकल्पा इच्छा ज्ञप्तिः। यतो हि इच्छा और ज्ञानम इत्यनयोः अविनाभावः, अविनाभाव जन्य जनकत्व भावः। ज्ञानजन्या भवेत् इच्छा, इच्छाजन्या यद्वा इच्छाजन्यं भवेत् ज्ञानं। स्वरत्तात्मा क्रिया वा यत्र यत्र अवसरे प्रवर्तते तत्र तत्र तत् एषणीयादि अनारूषित शुद्धेच्छादि मात्रात्मतत्त्वं शक्तिलक्षणम्। यत्र अवसरे स्वरत्तात्मा क्रिया कृत्य स्वरूपा वा तत्तत्त्वं शक्तिलक्षणम्। एषणीयादि अनारूषित एषणीयादि अनारूषित शुद्ध इच्छादि मात्र। शुद्ध इच्छा यत्र भवति एषणीयः विषयः तेभ्यः यत् न संपृक्तं तेभ्यः न स्पृष्टं तादृशं शुद्ध इच्छादि मात्र आत्मतत्त्वं भवति शक्तिलक्षणम्। तो अत्र शक्ति आत्मतत्त्वं तत्तत्त्वं शक्तिलक्षणम्। अत्र आत्मा इति तु नास्ति मूले, वर्तते वा? तो अत्र आत्मा अस्मिन् तादात्म्यादिविपेक्षया वर्तते। इच्छादिमात्रात्म तद इच्छादिमात्रात्मकं तत्त्वं शक्तिलक्षणं भवति। अत्र आत्म इति तादात्म्यादिपेक्षया वर्तते। व्यापकस्य तु देवी चिद्रूपस्य आत्मनः शिवात् अद्भुतानन्दा सा शक्तिः एवं व्यापकस्य चिन्मात्रं मयत्ताम् आत्मनो भावयतो योगिनः। व्यापकस्य अत्र व्यापकस्य अस्य अर्थः योगिनः। यदा अस्माभिः व्योमवद्व्याप्तदेहाय इति स्तूयते योगिनः परमेश्वरस्य वा परमेश्वरः अपि व्यापकः। यतो देवी चिद्रूपस्य आत्मनः शिवात् तस्य व्यापकस्य आत्मनः शिवात् अद्भुतानन्दाय या प्रसरति सा परमा शक्तिः। इदानीं शक्तिः परिभाष्यते। प्रसार्य तमात्मानं सर्वज्ञादिगुणैर्गुणी साभासा कथ्यते देवी शिवः परम कारणम्। शक्तिः परिभाषिता अत्र परमा शक्तिः और अपरा तत्तत्त्वं शक्तिलक्षणं। शक्तिलक्षणम् अनुद्य तदनन्तरं शक्तिः परिभाष्यते। यतः चिद्रूपस्य आत्मनः शिवात् व्यापकस्य चिद्रूपस्य आत्मनः शिवात् अद्भुतानन्दा शक्तिः प्रसरति सा भवति परमाशक्तिः। व्यापकचिन्मात्रमयताम् आत्मनो भावयतो योगिनो या आश्चर्यरूपा आनन्दात्मा शक्तिः शिवात् प्रसरति उन्मिषति सा परमा स्मृता तत्तत्त्वं शक्तिलक्षणम् इत्यर्थः। स्पष्टम्? कृष्णा जी? हाँ, स्पष्टं स्पष्टं। शुद्ध इच्छा ज्ञान, शुद्ध इच्छा एषणीयादि अनारूषित शुद्ध इच्छादि मात्रात्म यत्र एषणीयं यद् विषयादिकं भवति तेभ्यः अनारूषितम्। अत्र अनारूषितम् ऊष अत्र कस्मिंश्चित् दाहार्थं मन्ये भवति। अनारूषित शुद्ध इच्छादि मात्रात् एषणीयादि विषयेभ्यः विरहिता शुद्ध इच्छादि मात्रात्मक यत्तत्त्वं भवति तस्य नाम शक्तिलक्षणम्। और यस्य व्यापकस्य यतो हि व्यापकस्य चिद्रूपस्य आत्मनः शिवात् सा परमा शक्ति सा अद्भुतानन्दा प्रसरति
अद्भुतानन्दा ये आनन्दः अत्र अद्भुतानन्दः नाम विस्मयः योगी भूमिका यत्र यस्मिन् भूमिकाम् आरूढः योगी योगिनः विस्मयः भवति अद्भुतम् अहो शास्त्रम् अहो गुरुः अहो ज्ञानम् अहो पुण्यं फलितं दृढा इत्यादिवत् योगी स्मयति यद्वा स्मयः योगिनः स्मयः वियति भवति अद्भुतानंद सा अद्भुतानंद रूपा शक्तिः परमा शक्तिः परमा स्मृता तत्तत्त्वं शक्तिलक्षणम् इति द्विभिः इति एतावता शक्तिलक्षणं प्रतिपादितम्। एवं लक्षितशक्ति अवष्टम्भविस्फारेण शक्तेः यत् एक अनारूषिता प्रथमः द्वितीयः परमा शक्तिः अद्भुतानन्दरूपाया शक्तिः एतावता प्रोक्तं तस्या एव अग्रे विस्तारः भवति। विप्रसार्य तमात्मानं सर्वज्ञादिगुणैर्गुणी सा भासा कथ्यते देवी शिवः परमकारणम्। सर्वज्ञादिगुणैः तम आत्मानं विप्रसार्य विप्रसारः भवति विकास्य विप्रसारेण प्रसरणं विकासः तम आत्मानं सर्वज्ञादिगुणैर्गुणी तम आत्मानं विप्रसार्य सा भासः कथ्यते देवी प्रसरति अस्य पूर्वार्धः अत्रैव वर्तते। प्रसरति अद्भुतानन्दा सा शक्तिः परमामता परमास्मृता विप्रसार्य तमात्मानं सर्वज्ञादिगुणैर्गुणी सा भासः कथ्यते देवी शिवः परमकारणम्। सर्वज्ञादिगुणैरिति तद्विमर्शनेन आत्मानं विप्रसार्य बहिरकल्पिता वृत्तिर्महाविदेहा ततः प्रकाशावरणक्षयः। ये ब्रह्मसूत्रे योगसूत्रे यत् विप्रसार्य इत्यस्य व्याख्या वर्तते। विप्रसार्यः भवति प्रसरस्य प्रतियोगित्वं बहिरकल्पिता वृत्तिर्महाविदेहा विदेहा ततः प्रकाशावरणक्षय। योगसूत्रे तु विप्रसरः भवति प्रसरस्य प्रसरनिरोधः इति स्थित्या विकास्य अत्र ये विकास एव तावत् अस्मिन् उपाये विज्ञानभैरवी अपि विकास्य एव उपायः विकास्य विप्रसार्य इति स्थित्या विकास्य सर्वज्ञादिगुणैर्गुणैः तम आत्मानं विप्रसार्य इत्यस्य विकास्य इति एव अर्थः अनेन उद्योतकारेण कृतं। तैरेव सर्वज्ञत्वादिगुणैर्गुणी सम्पन्नः स सर्वज्ञत्वादि आभास विमर्शनादेव सा भासः शिवः कथ्यते। आवहिकस्तु शिवः परमशिवः अनुत्तरः अत्र सर्वज्ञादि आभास विमर्शनादेव सा भासः शिवः कथ्यते। एतदेव स्फुटयति सर्वज्ञं परितृप्तश्च यस्या बोधो यनादिमान् स्वतन्त्रो यप्रलुप्तश्च यश्च वानन्तशक्तिकः शक्तिमान् गुणभेदेन स्वगुणान् विन्दति गुणी पृथक् भेद विभेगेन नानात्वं विमृशेदिह ससाभास इति प्रोक्तो निराभासस्तु कथ्यते। क्या ये किं नाम साभासत्वं? साभासः कथ्यते देवी शिवः परमकारणम् इति आदौ आभासः किम् इति ज्ञातव्यम्। तो आभासः साभासः आभास सहितः यः शिवः भवति स कीदृशः? सर्वज्ञ नित्यतृप्ति अनादिबोधः नित्यमलुप्तदृक्शक्तिवान् एवं पंचभिः स्वातन्त्र्यम् सर्वज्ञत्वं नित्यतृप्तिः अनादिबोधित्वम् और स्वातंत्र्यं नित्यमलुप्तदृक् शक्तिमत्ता इति पंचभिः शवलितः पंचभिः उपेतः शक्तिमान् गुणभेदेन स्वगुणान् विन्दते गुणी स्वगुणान्
सर्वज्ञत्व सर्वकर्तृत्वादि गुणान यह गुणी अर्थात गुणोपेतः यह विन्दते स्वगुणान् विन्दते पृथक् भेद विभेदेन नानात्वं विमृशेद्य यश्च पृथक् भेदादिभिः नानात्वं विमृशति तस्य नाम साभासः आभासेन युतः शिवः निराभासस्तु कथ्यते परितृप्तो नैराकांक्षेण तत् आकांक्षायाः अभावात् परितृप्तः चिदानन्दघनः अनादिमान् न तु भावनोत्थः स्वतंत्रो न तु भेदेश्वरवत् कर्मफलप्रपाकाद्यपेक्षा अप्रलुप्तो न तु ब्रह्मादिवत् स्वापादि आवृतः अनन्तशक्तिकः शक्तयोः अस्य जगत्कृत्स्नम् इति स्थित्या मरीचिरूप अशेष विश्वशरीरः शक्तिमान् इति समुत्पन्न यथा लक्षित परशक्ति स्वरूपः गुणानां सत्वरजस्तमसां भेदेन चिद्भुवि देहादि प्रमातृता निमज्जनोत्थेन विदारणेन स्वगुणान् सर्वज्ञत्वादीन् लभते तैरेव च गुणैर्गुणी भेदानां गुणैर्गुणी इत्यस्य सर्वज्ञत्वादि नास्ति किन्तु सत्वरजतमसां भेदेन चिद्भुवि देहादि प्रमातृता निमज्जनेन निमज्जनस्य उत्थेन विदारणेन स्वगुणान् तत्र सत्वरजतमादिषु सत्सु एभ्यः गुणेभ्यः देहादि प्रमात्रता निमज्जनात् उत्थानं भवति तेन विदारणं एतेषां विदारणेन स्वगुणान् सर्वज्ञत्वादीन् लभते अत्र केवल सर्वज्ञत्वादीन् यदस्माभिः केवलं साक्षात् सर्वज्ञत्वादि गुणान् गुणी इति सर्वज्ञत्वादीन् इति प्रोक्तं तत् सत्वरजतम इत्यादीनां भेदेन चिद्भुवि देहादि प्रमात्रता देहाभिमानादि निमज्जनेन यत् संभवति तस्य विदारणेन तस्य नाशेन यत् स्वगुणान् सर्वज्ञत्वादीन् लभते तेरैव च गुणैः गुणी भेदानां सर्वज्ञत्वादि विशेषाणां व्याख्यातदृशा व्यावृत्तिकृतो यः पृथग्विभेदस्तेन नानात्वं विचित्राभासरूपतां य आत्मनो विमृशेत् स साभास इत्युक्तः तो एतावता साभासः मीमांसितः इदानीं निराभासः तस्तु उच्यते तमः नाहमस्मिन् चान्योऽस्ति निराभासस्तदा भवेत् सावस्था परं प्रोक्ता शिवस्य परमात्मनः यावत् सर्वज्ञत्वादि गुणानां तत्र संपर्कः विद्यते नित्यतृप्ति सर्वज्ञ नित्यतृप्ति अनादि बोध इत्यादि गुणानां यावत् समावेशः तावत् साभासः यदानीं अहम् इदम् इत्यादि भेदाः विगलिताः तदानीं निराभासः सावस्था परमा प्रोक्ता शिवस्य परमात्मनः शिवस्य सा निराभासावस्था परमा अवस्था वर्तते आभासेभ्यो ग्राह्यग्राहकविमर्शात्मकेभ्यो निष्क्रान्तः चिद्विमर्शैक परमार्थः तदुक्तं प्रत्यभिज्ञायां सर्वथा तन्त्रालीना अनन्ततत्त्वौघनिर्भरः शिवश्चिदानन्दघनः परमाक्षर विग्रहः ये परमः यत् निराभासावस्था परमेश्वरस्य या भवति स भवति परमाक्षर विग्रहः चिदानन्दघनस्य यदानीं सर्वथा तु अन्तरालीन अनन्ततत्त्वौघनिर्भर पुरा यत् तत्त्वौघनिर्भर यत् प्रोक्तं ये पृथक् पृथक् विभेदेन नानात्वं यस्य विमर्शः भवति येन विमृश्यते साभासेन शिवेन तादृशी अवस्था यत्र न भवति अंतर्लीना जायते ग्राह्यग्राहक संवित्तिः नाहमस्मि न चान्योऽस्ति इत्येव भेदः तदानीं भवति तदानीं निराभासः परमः शिवः भवति शिवश्चिदानन्दघन परमाक्षर विग्रह एतद्
एतद्दशा समापन्नस्य योगिन ईदृशी स्फुरत्ता इत्याह। तो ये योगिनः निराभास दशां समापन्ना। अत्र समापत्तिः यथा अस्माभिः स्वात्मा भेदेन अभ्युपगतिः मन्यते, सा अवस्था शैवागमिकाः समापत्तिः समावेशः समापत्तिः इत्यादि शब्देभ्यः सा एव दशा निर्दिश्यते। एतद्दशा समापन्नस्य च योगिनः ईदृशी स्फुरत्ता इत्याह। तो तत्र शिवस्य तु भवति एव, किन्तु निराभास शिवेन ऐक्यं प्राप्तस्य समापन्नस्य योगिनः दशा अपि ईदृशं किं भवति, तस्यापि ईदृशी स्फुरत्ता भवति। तेन एवम् अनुभूयते यत् नाहमस्मिन् चान्योऽस्ति ध्येयं चात्र न विद्यते आनन्दपदसंलीनं मनः समरसीगतम्। समरसी भावः मनसः समरसी भावः और आनंद पदे मनः लीनः। मनः आनंद पदे लीनः और स्वपर भेदः तत्र न भवति। नाहमस्मिन् चान्योऽस्ति परामर्शः इदन्ता परामर्शः तत् यस्य अनंत विस्तरः यद्भवति अहन्तायाः इदन्तायाः तत्सर्वं स्वस्मिन् प्रविलाप्यते। तो एवं स्वपर भेदः तत्र न भवति और ध्येयः अन्यत् तत्र सद्वितीयत्वाभावात् ध्येयः पितर न विद्यते। मनः आनन्दपदे लयं गच्छति, अतएव समरसीगतम् आनन्दपदसंलीनं मनः सामरस्यं समरसतां प्राप्नोति। अन्यो मद व्यतिरिक्तो नीलादि ध्येयम् अनुग्राहकत्वेन बुद्धोपस्थापितं नास्ति इति। तत्र एवं विधाः एदं विधः निराभासेन शिवेन समापन्नः योगी एवं योगिना एवं अनुभूयते। एतत् पदलाभाय शाम्भोपायम् उपदिशति। एतत् ईदृशं पदं निराभास शिवस्य समापत्तिः कथं स्यात्? कृते शाम्भवोपायः आदिशति देवः। देवः कः? नेत्रनाथः। नेत्रनाथः देव। अत्र पृष्ठी भगवती पार्वती और नेत्रनाथः भगवान देवः किं गुरुः उपदेष्टा। नोर्ध्वे ध्यानं प्रभुञ्जीत नाधस्तान्न च मध्यतः नाग्रतः पृष्ठतः किंचित् अपठ्यताम्। नाग्रतः पृष्ठतः किंचित् पार्श्वयोरुभयोरपि नान्तःशरीरसंस्थाने न बाह्ये भावयेत् क्वचित् नाकाशे बन्धयेत् लक्ष्यं नाधो दृष्टिं निवेशयेत् न चाक्ष्णोर्मीलनं किंचित् न किंचित् दृष्टिबन्धनम् अवलम्बं निरालम्बं सालम्बं न च भावयेत् नेन्द्रियाणि च भूतानि शब्दस्पर्शरसादि सर्वं त्यक्त्वा समाधिस्थः केवलं तन्मयो भवेत्। यत् किमपि यत्नसाध्यं भवति, यत्नसाध्यं यद् भवति तत् शाम्भवोपायस्य प्रतियोगित्वं भवति। शाम्भवो हि नाम प्रतियोगिता। शम किं भवति? शम नाम शांति प्रशमः शम मंगलवाचक। तस्मात् यद् भवति तस्मात् यद् संभवति तस्य नाम शंभुः। तत्संबंधी शाम्भवः। तस्य उपायः शाम्भवः। शाम्भवोपाये किमपि न क्रियते। त्यज ध्यानं सर्वत्र न किंचित् हृदि धारय नोध्वे ध्यानं प्रयुज्येत। द्वादशान्ते ध्यानं न कुर्यात् नादस्तात् कालाग्निरुद्रादौ अपि ध्यानं न कुर्यात्। मध्यतः मध्यवर्तीषु भुवनेषु स्थानेषु वा अत्र मध्यतः इति अग्रता पृष्ठतः तत्पुरुषान् वामदेव सद्योजात इत्यादि भुवनेषु इत्यादि मंत्रेषु और कलासु निवृत्ति प्रतिष्ठा इत्यादि कलासु कस्मिंश्चिदपि ध्यानं न कुर्यात्। नाग्रता
अतः निश्चल भावः अत्र निश्चल भावः पार्श्वयोः अधः कंदादो मध्ये हृदादो अच्छा हृदयादो अग्रतः पृष्ठतः पार्श्वयोः तत्पुरुष सद्यो जातादि रूपम अंतः शरीरम् आमूलात् किरणाभासां सूक्ष्मात् सूक्ष्मतरात्मिकां चिन्तयेत्तां द्विषट्कान्ते शाम्भवीं शाम्यन्तीं भैरवोदय विज्ञान भैरवे यत् प्रोक्तम् आमूलात् मूलाधारम् आरभ्य किरणाभासां सूर्य चंद्र कोटि सुशीतलम इत्यादिवत् सूक्ष्मां और सूक्ष्मतरात्मिकां सूक्ष्मा सूक्ष्मे ततः अपि सूक्ष्मतरा यत् ये विशेषूर्णेव लक्ष्यते कुंडलिनी भगवती तां नाम भगवतीं चिन्तयेत् द्विषट्कान्ते द्वादशान्ते भैरवोदय यदानीं शाम्यते स भैरवे स्वकीये तस्मिन् प्रविलीयते तदानीं भवति भैरवी भावस्य उदयः भवति तच्च न करणीयम् अस्यापि यत्र क्वापि चिन्तयेत् ध्यायेत् एवं कुर्यात् इति लिखितं तत् सर्वं शाक्तम् आणवः वा उपायः आणवम् उपायः शाम्भवे उपाये किमपि न करणीयम् इतिवत् न बाह्य अभ्यन्तरेऽपि नहि बाह्ये अभ्यन्तरे वेद्यमाने सर्ववेद्येषु शून्यता तामेव मनसा ध्यायन् विदितोऽपि बाह्ये ध्यानं न कुर्यात् तो तर्हि किं कुर्यात् आकाशे कुर्यात् आकाशः बहिरपि वर्तते अभ्यन्तरेऽपि वर्तते आकाशे बाह्याभ्यन्तर विभागः नास्ति नाकाश तेजसा सूर्यदीपादैराकाशे शबलीकृते दृष्टिं निवेश्य तत्रैव स्वात्मरूपं प्रकाशते यथा दृष्टिं स्थिरं कृत्वा सूर्यस्य चन्द्रमसः दीप इत्यादीनाम् आकाशे तत्तत् ज्योतिषु ज्योति इत्यस्मिन् यत् आकाशः वर्तते सूर्याभ्यन्तरे नीला दीपस्य शिखा नीला चन्द्रमसः मध्ये नीला येषां ज्योतिषु यद् नीलम् आकाशवर्णं यत् आकाशाकृतिः भवति निवेश्य तत्रैव तम् एव स्वात्मानम् आत्मरूपेण भावयन् किं भवति स्वात्मरूपं प्रकाशते आत्मनः सर्वव्यापकत्वम् अनुभूयते तच्च न करणीयम् नाधः कूपादिके महागर्ते स्थितोपरि निरीक्षणात् सम्यक् सत्यश्चित्तलयः स्फुटम् कूपादि महागर्ते स्थित्वा उपरि निरीक्षण यदि कूपे कश्चित् प्रविशेत उपरि सः दिवि एव तारागणानां दर्शनं करोति तारागणानां दर्शनं न कुर्यात् कूपादिषु महागर्ते निपतितः यदा उपरि निरीक्षते उपरि अवलोकयति तदानीं तारा इत्यादीनां दर्शनं भवति तस्य मतिः निर्विकल्पा जायते निर्विकल्पा कथं यदि एक सविकल्प यतोहि तत्र वेद्यं किमपि न भवति केवलं तारक दिव्यपि यः कूपे निपतितः तदानीम् उपरि आकाशे तारामण्डलम् अवलोकयति तो अविकल्पमतेः तादृशस्य अविकल्पमतेः सम्यक् चित्तलयः भवति चित्तं प्रविलीयते तो तत्र चित्तलयम् अपि किं भवति कदाचित् कं भवति चित्तलये कदाचित् पुनः व्युत्थानं भवति पुनरपि जननं भवति न चित्तस्य पुनः चित्तवृत्तीनाम् उदयः भवति तथैव अस्यापि शाम्भवोपाये नास्ति उपादेयत अस्य उपायस्य अपि शाम्भवोपाये शाम्भव आवेशे अस्य उपादेयता नास्ति तर्हि किं कुर्यात् विज्ञानभैरवे या काचन उपायाः निर्दिष्टाः तान् एकैकं कृत्वा प्रत्याचष्टते प्रथमं यत् न ध्यायतो न जपतः
स्याद्यस्या स्याद्यस्या न ध्यायतो न जपतः यस्य स्यात् अग्रिमः न स्फुरति स्याद्यस्या अनुपायतः न ध्यायतो न जपतः यस्य एवमेव शिवा यस्य न ध्यायतो न जपतः तम नुमः भक्तिशालिनम्। ये अस्य उत्पलदेवाचार्यस्य स्तोत्रं वर्तते। तो न ध्यायतो न जपतः यद् न ध्यायतो न जपतः यस्य स्यात् अग्रे न स्फुरति यस्य स्यात् न ध्यायतो न जपतः एवमेव शिवाभासः तम नुमः भक्तिशालिनम्। भक्ति संवेगेन यस्य एवं विधाः समापत्तिर्भवति तम नुमः। तो अत्र ध्यानादिकम् आदौ निरस्यते। ध्यानास्य अत्र ऊर्ध्व कंद मध्ये अग्रतः पृष्ठतः इति एकैकं कृत्वा निरस्यते। ध्यान प्रकारः तु विज्ञान भैरवरीत्या एव। तेजसा जातं कूपादिके महागते एवमेव निमील्यादौ नेत्रे कृष्णाभमग्रतः प्रसार्य भैरवं रूपं भावयंस्तन्मयो भवेत्। तत्र बाह्ये अभ्यन्तरे अक्षणोर्मीलनं चक्षुंसि निमील्यादौ नेत्रे कृष्णाभमग्रतः नेत्रं निमील्य अग्रे यत्किमपि पुरा दृश्यजातं यत् पुरा पश्यन्नासीत् तम भावनया निरस्य केवलम् अंधकारमात्रम् अवलोक्य तस्य तत्सर्वं तेन अंधकारेण ग्रस्तं तमसा ग्रस्तं कृष्णाभेन ग्रस्तम् इति भैरव रूपं भावयन् स स्वतः अपि भैरव रूपं प्राप्नोति। तच्च शाम्भवोपायः नास्ति। तो दृष्टिबंधनम भविष्यति। दृष्टिबंधनम त्राटकम इत्यादिभिः। तच्च नास्ति निर्वृक्ष गिरिभित्यादि देशे दृष्टिं विनिक्षिपेत निलीने मानसे भावे वृत्तिक्षीणः प्रजायते। यस्मिन् देशे यद् भवतां गृहात् समुद्रः कियत् दूरं वर्तते? 2 किलोमीटर है। पैदल चल जाए। समुद्रतटे गत्वा तस्य क्षितिजे यत्र समुद्रः मिलति तस्य सन्धिस्थाने यावत् दृष्टिः गच्छति तावत् प्रसार्यताम्। प्रसार्य तदनन्तरं किञ्चित् अभ्यासेन मनोलयः भवति। वृत्तीनां क्षयः जायते। वृत्तयः क्षीणा भवन्ति। तो तस्यापि शाक्तोपाये अन्तर्भावात् शाम्भवोपायत्वेन नास्ति किञ्चित् करत्वम्। अवलम्बयते इति अवलम्बो ध्येयः आकारः। भावे त्यक्ते निरुद्धाचित् नैव भावान्तरं व्रजे तदा तन्मध्यभावेन विकसत्यति भावना इति निरालम्बः। तु निरालम्बः अत्र कति गणिताः? एकैकं कृत्वा नूर्ध्वे ध्यानं ऊर्ध्वध्यानम् अधध्यानम् अग्रध्यानं पृष्ठताध्यानम् ओयतो ध्यानम् अंतःशरीर संस्थाने बाह्ये भावना नाकाशे भावना अपि शाम्भव उपाये न क्रियते। आकाशे लक्ष्यबन्धनम् अधः दृष्टिनिपातः अक्षणोर्मीलनं न किंचित् दृष्टिबन्धनं दृष्टि निर्वीक्ष भित्ति कुड्यात् इत्यादिवत् तत्र दृष्टिं प्रसारयत अस्यापि अत्र किमपि उपादेयत नास्ति। अवलम्बम् इदानीम् अवलम्बं सालम्बम् इत्यस्य अकिञ्चित्करत्वम् उच्यते। किन्तु आदौ किं नाम अवलम्ब इति यावत्तु ज्ञातव्यम्। भावे त्यक्ते निरुद्धः चेत् नैव भावान्तरं व्रजे। कश्चित् भावः मनसि आगच्छति तं त्यक्त्वा यावत् अपरः भावः समुदयति तस्य मध्यमे
पूर्ववर्तिनः परित्यक्तस्य भावस्य उदीयमानस्य भावस्य अंतराले या अवस्था भवति सा भवति तन्मध्यभावेन विकसत्यति भावना। पाठांतरे मम पाठे विकासं याति भावना इतिवत् तच्च न करणीयम्। निरालंब ये सालंबः, ये भावे त्यक्ते निरुद्धा चेत् ये सालंबः। पूर्वभावेम् अवलंब्य यदा अग्रिमः भावः यदानीम् उदेति। दिवाकर जी सन्ति? जी स्वामी चरण ग्रन्थः वर्तते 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 स्वामी चरण। भावे भावे त्यक्ते निरुद्धा चेत् नैव भावान्तरं व्रजेत् इति तु सालंबः। निरालंबः अवलम्बः इति नहीं, ये भावे त्यक्त्वे पूर्वभावस्य अवलम्बनं भवति, अग्रिमस्य भावस्य अवलम्बनं भवति। भावद्वितयोरन्तराले यत् भावनायाः विकासः भवति तो तत्र आलम्बनं तु भवति एव। अतैव सालम्बः तु तादृशः सालम्बः भावना अपि शाम्भवोपाये नैव उपादेय। निरालंबः किम्? उभयोर्भावयोर्ज्ञाने, उभयोर्भावे पूर्ववर्ती भावे यत् पुरा त्यक्तम् अग्रिमः यः भावः उदैति भावयोर्ज्ञाने ज्ञात्वा मध्यं समाश्रयेत्। उभयोः परित्यागेन मध्यभावम् एव समाश्रयेत्। युगपच्च द्वयं त्यक्त्वा मध्ये तत्त्वं प्रकाशते। पुरा किं मनसि आयातः भावः किं भावितं तं विस्मार्यताम्, अग्रे किम् उत्पत्स्यति तं च विस्मार्यताम्। अंतराले भावना द्वितयोर अंतरवर्तिनं भवति, तदानीं तत्र तत्त्वज्ञानं भवति, तत्त्वं प्रकाशते। तथापि अत्र निरालंबस्य अपि अत्र आवश्यकता नास्ति। सहालंबनेन वर्तते न सालंबं साकारं ज्ञानम्। निरालंबम, सालंबम, निरालंबम और सहालंबम। सहालंबस्य सालंबस्य साकारं ज्ञानं सहालंबम तच्च न अत्र न अपेक्षते। शाम्भवोपाये तस्य अग्रिमः कस्मैचित् न स्फुरति। न ध्यायतो न जपतः स्याद् यस्य अप्रयत्नतः। एवमेव शिवाभासः तं नुमः भक्तिशालिनः। नेन्द्रियाणि न भूतानि इति तत्तद्धारणा पटलोक्तनीत्या सर्वं त्यक्त्वा इच्छायामथवा ज्ञाने जाते चित्तं निवेशयेत्। तत्र बुद्ध्यानन्यचेतास्ततः स्यात् आत्मदर्शनम्। ये सर्वाणि उपायानि सर्वे उपायाः शाक्त आणवाः, केचन शाक्ताः, केचन शाम्भवाः सन्ति। प्रायशः सर्वे शाक्ताः। उपाय नाम शाक्तः। उपायत्वम् उपेयत्वं नाम उपायो हि नाम शाक्तोपायः। शाम्भवोपाय अत्र उपायत्वं केवलं नामतः औपचारिकं भवति। इच्छायाम् अथवा ज्ञाने जाते चित्तं निवेशयेत्। कस्मिंश्चित् इच्छा कुतस्मात् उदेति? इच्छायाम् अथवा ज्ञाने स्वेच्छाया प्रथमा त्रुटिः यत् शिवदृष्टि इत्यस्मिन् प्रोक्तं। दरदर्शने द्रुतपाठे चर्मधातु विसर्गे अति क्रोधे अतिक्रुद्धः प्रहृष्टो वा किं करोमि इति वा मृशन् ध्यायन् धावन् वा यत् पदं गच्छेत् तत्र स्पन्दः प्रतिष्ठितः। तत्र इच्छायाम् अथवा ज्ञाने इच्छायां वा यदानीं मनसि ज्ञानं जायते, काचित् इच्छा उत्पद्यते तदानीं तत्र चित्तं निवेशयेत्, चित्तं तत्र धारयेत्। तत्र बुद्ध्या नन्यचेताः ततः स्यात् आत्मदर्शनम्। तस्मिन्नेव इच्छायां ये इच्छा कुतस्मात् उत्पन्ना, ज्ञानं कुतस्मात् जातं, तत्र यद् अनन्यचेत चित्तेन एकाग्रतया बुद्ध्या यदानीं तत्र
तस्य अनुसन्धानं क्रियते तदानीम् आत्मदर्शनं भवति। तस्यापि सहालम्बनम् इत्यस्यापि ज्ञानस्य अत्र आवश्यकता नास्ति। इतिवत् नेन्द्रियाणि न भूतानि इति तत्तद्धारणापटलोक्तनीत्या सर्वं त्यक्त्वा, धारणापटले यत्किमपि प्रोक्तम् आसीत् तत् सर्वं परित्यज्य समाधिस्थ इति अकिञ्चित् चिन्तकत्वेन अकिञ्चित् चिन्तकस्य गुरुणा प्रतिबोधता। ये सांभवोपायस्य लक्षणं प्रोक्तं तन्त्रान्तरेषु तन्त्रसारे। किञ्चित् चिन्तकस्यैव गुरुणा प्रतिबोधता आवेशः जायते यश्च सशाम्भव इति रीतः। सर्वं त्यक्त्वा समाधिस्थ इति अकिञ्चित् चिन्तकत्वेन किञ्चित् अपि न चिन्तयेत्। स्वस्वरूप विमर्शन प्रवणः तन्मयः। स्वस्वरूप विमर्शः अपि चिन्तनं न भवति। केचन अत्र विषये भ्रान्ताः सन्ति यद् विमर्शः चिन्तनं भवति। विमर्शन प्रवणः तन्मयः स्वरूपेण तादात्म्यावपन्नः इति आनन्दपदसंलीन समरसज्ञानमयः स भवति कः शाम्भवाविष्टः। या च एवं भूता दशा सावस्था परमा प्रोक्ता परस्य परमात्मनः निराभासं पदं तत्तु तत्प्राप्य। तो सा अवस्था परस्य परमात्मनः परमेश्वरस्य निराभास अवस्था प्रोक्ता। पदं तत्तु तत्प्राप्य विनिवर्तते अर्थात सांसारिकीं स्थितिम् उज्झति। ये तत्प्राप्य विनिवर्तते इति यहापि स्पष्टं नास्ति। मन्ये तत्प्राप्य न निवर्तते इति तु स्पष्टतरम् अस्मत् रीत्या। निराभासं पदं तत्तु तत्प्राप्य विनिवर्तते। तत्प्राप्य विनिवर्तते सांसारिकीं स्थितिम् उज्झति इत्यप्यस्य समीचीनं पदसंगतिः न प्रतीयते। सा अवस्था एभ्यः उपायेभ्यः विना एव या अवस्था उदयति सा अवस्था परमावस्था परस्य परमात्मनः परमावस्था तस्य पदं निराभासम्। नहीं तत्तु तत्प्राप्य पदं तत्तु तत्प्राप्य न निवर्तते इति तु अस्माकं पक्षः। विनिवर्तते भूयः स्यात् प्रतिमीलनम् इति शैवागमिकानां ये सातत्यं वर्तते। किं सततं पंचकृत्य विधायिने पंचकृत्य सततं भवति तो ततः विनिवर्तते। पंचकृत्यात् विनिवर्तते साभासः निराभासः सन्नपि साभासकृतौ अवतरति इत्येवस्य एतेषां मते। अस्माकं मते समीचीनं पाठः तत्प्राप्य न निवर्तते। अतश्च यः भावयेदेवमात्मानम् आत्मनो भावनाबलात् सगच्छेत् परमं शान्तं शिवमत्यन्त निर्मलम् आत्मनो निर्विकल्प संवेदनस्य या भावना। ये अत्र किञ्चित् मूलं विचार्यते। एवं आत्मानम् आत्मनः आत्मानम् आत्मनो भावनाबलात्। अत्र ये भावना यत्पुरा प्रोक्तं भावनाकरणादिभिः सकृत् ज्ञाते सुवर्णे किं भावनाकरणादिभिः तादृशी भावना अत्र नाभिप्रेता। आत्मानम् आत्मनो भावनाबलात् आत्मभावना बलात्। यथा औपनिषदः कथयन्ति उपलब्धस्य आत्मभावः प्रसीदति। अस्ति इत्येवोपलब्धस्य एवम् अस्ति इति भावनया एव आत्मभावः प्रसीदति। भावनाबलात् आत्मना स परमं शान्तम् अत्यन्तं निर्मलं शिवं गच्छति प्राप्नोति। निर्विकल्प संवेदनस्य या भावना विकल्पहानेन संपादना। निर्विकल्प ये वेदांत प्रक्रियायाम् अपि वर्तते। सविकल्प
वाक्यार्थोपस्थाने सविकल्प वृत्ति ज्ञाने सविकल्प वाक्यार्थोपस्थितिरंगम। निर्विकल्प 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 वृत्ति ज्ञाने निर्विकल्प ज्ञाने निर्विकल्प पदार्थोपस्थितिरंगम। तो अत्र यतो हि निर्विकल्पं ज्ञानम् अपेक्षते तो निर्विकल्पं सविकल्पेन तो न भविष्यति। भविष्यति क्यों जी दिवाकर जी? निर्विकल्पः सविकल्पेन न भविष्यति। जी निर्विकल्पः विकल्प प्रहाणेन भवति। विकल्पहानेन संपादितं यस्याह यद्बलं विमर्शदार्ढ्यं तेन भावयेत्। जी ये स्पष्टं जातं न वा? आत्मनो निर्विकल्प संवेदनस्य या भावना विकल्पहानेन संपादना तस्या भावनायाः यद्बलं विमर्शदार्ढ्यं तेन भावयेत्। विमर्शदार्ढ्येन भावयेत्। किंच तत्तत्त्वमेकं सर्वत्र पठ्यताम्। तत्तत्त्वमेकं सर्वत्र भवति मृत्युजिच्छिवं यच्च अमृतेशं परमं तृतीयं पदमुत्तमम् आख्यातं तव देवेशि किमन्यत् कथयामि ते एवं एतावता स्वात्माभिन्नं मृत्युजित् शिवं मृत्युंजयं भगवन्तं भगवद्विषयं यत्किमपि एकं तत्त्वं सर्वत्र भवति। सर्वत्र नाम सर्वव्यापकम् एकं सद्वितीय रहितं यत् मृत्युजित् तत्त्वं यद् भवति यच्च अमृतेशम्। अमृतेशं पुरा अमृतेशम् इत्यस्य व्याख्या जाता। परमम् अमृतेशं परमं तत् ये कदाचित् स्मर्यते भवता अमृतेशम् इति अमृतस्य उत अमृतत्वस्येषानु यदन्नेनाभि अमृतेशम् अमृतत्वस्य आत्मनः सर्वव्यापकस्य सर्वज्ञस्य सर्वकर्तृत्वस्य सर्वेश ईश्वरस्य यत् परमं तृतीयं पदम् उत्तमं तृतीयं पदं प्रथमं तु प्रणवः आसीत् ओंकारः, द्वितीयः अमृतबीजम् अमृतेशम् अमृतेश बीजम् तृतीयं पदं यदासीत् सः तदत्र किम् आख्यातम्। यदि अत्र ओम प्रणवस्य स्थूले द्वितीयस्य सूक्ष्मे योगे तृतीयस्य परयोगे अत्र परयोगेन सम्बन्धः एतावता मीमांसितम्। यत् तृतीयम् उत्तमं पदं व्याख्यातम् अन्यत् किं कथयामि ते अन्यत् सर्वत्र क्षित्यादिनाशितान्ते तदेव एकमद्वितीयं तत्त्वं पारमार्थिकं स्वरूपं शिवः शिवं श्रेयो रूपं मृत्युजित् भवति। तृतीयम् इति प्रोक्त स्थूल सूक्ष्म ज्ञानद्वयापेक्षया तृतीयं परमयोगः। तव इत्यनुग्रहैकपरायाः किमन्यत् कथयामि इति नातो अन्यद् रहस्यं कथनीयं किञ्चिदस्ति इत्यर्थः। त्वदनुग्रहैकपराया तव इति अनुग्रहैकपराया तस्मात् अनुग्रहैक मुख्यकृत्यत्वात् भगवती अनुग्रहपरा परा एव भगवती देवी इति पदेन सूच्यते। परा भगवती यद्वा लोकानु ग्रन्थस्य आरम्भे यत् प्रोक्तं यत् लोकानाम् उपकाराय भगवती परमेश्वरं पृष्टवती अतैव अनुग्रहैकपरायाः मम किमपि गोपनीयं नास्ति सर्वं तत्कृते मया रहस्यम् उद्घाटितं नान्योन्यद् रहस्यं कथनीयं किञ्चिदस्ति इत्यर्थः। एवम् एतदुपसंहरति मृत्युजिता व्याप्तं विमुच्यते। तो अस्य फलं किमस्ति? ये षट्त्रिंशत् तत्त्वात्मकं प्रपञ्चं कालाग्न्यादिशिवान्तं यत्किमपि वर्तते तत् सर्वं मृत्युजिता मृत्युजित् भट्टारकेन मृत्युंजयेन भगवता सर्वं व्याप्तं
सर्वं ध्यात्वा व्याप्तं विमुच्यते। व्याप्तं ध्यात्वा विमुच्यते इति पदसंगतिः समीचीनं। सर्वं भगवता मृत्युंजयेन व्याप्तम् इति ध्यात्वा इति ध्यानेन विमुच्यते, मुक्तः भवति। सर्वकालं तु कालस्य वञ्चनं कथितं प्रिये एवं विधं देवी मया ते प्रकटीकृतम्। सर्वकालं तु कालस्य वञ्चनं कथितं प्रिये। सर्वकालम् अकालकलितचिद्धाम समावेशोपदेशात् प्रकृतम् उपसंहृत्य पूर्वस्तुतम् उपसंहरति। एतच्च सर्वकालं तु कालस्य वञ्चनं कथितं प्रिये। कालस्य वञ्चनं यदि कस्मिंश्चित् एकस्मिन् देशे कस्मिंश्चित् कालपरिच्छिन्ने अंशे कालस्य वञ्चनं स्यात् चेत् तत्तु वञ्चनम् एव न भविष्यति। वञ्चनं नाम अतिक्रमणं, कालस्य अतिगमनं, तन्न भविष्यति। भविष्यति वा? तो सर्वकालं कालस्य वञ्चनं भवति, तत् सदैव चिराय, अर्थात कालादि ये भगवान अकालकलितः। तो अकालकलितः अकालकलितत्वं नाम कस्मिंश्चित् कालपरिच्छेदे अकालकलितत्वं न कल्प्यते। अकालकलितत्वं भवति कालात् पूर्वं यदा अनाद्यन्तो पराधीनः स्वाधीन भुवनत्रयः जयत्यविरतो व्याप्त विश्वः कालो विनायकः। यत् काल विनायकः यद्वा अत्र अस्मिन् प्रसंगे भगवान मृत्युंजयः कस्मिंश्चित् कालपरिच्छिन्ने अकालकलितः नास्ति, तत्तु विसंगतं, तत्तु पौर्वापर्य विरोधः समायाति। तो अकालकलितः सर्वकालं तु कालस्य वञ्चनं यत् मया कथितं पुरा एकवारम् अस्य प्रसंगः आगतः। एवं तु त्रिविधं देवी मया ते प्रकटीकृतं। कालस्य वञ्चनं नाम योगः न अनेन अभ्यास योगेन मृत्युजुत भवति नरः। तत्र कालवञ्चनं नाम कश्चित् तत्र कालः समनी उन्मनी दशायां कालस्य वञ्चनम् आसीत्। भवता कदाचित् स्मर्यते, विस्मृतं वा? कस्मिंश्चित् अध्याये पूर्वमेव आसीत्। तत्र कालवञ्चन योगः आसीत्। योगाभ्यासेन मूर्धनि तालु आज्ञा समनी उन्मनी इत्यादि शक्ति व्यापिनी समनी उन्मनी दशायां कालः वञ्च्यते। समनी दशायां कालातीतः भवति न, तत्र कालात् समनी दशायां कालावच्छिन्नः भवति। कालावच्छिन्नः भवति। उन्मनी दशायां कालं मथ्येति। उन्मनी दशायां योगिनः कालस्य वञ्चनं भवति। ये कालवञ्चन नाम योगः परमदुर्लभः। तस्य कालवञ्चन योगेन किं भवति? मृत्युजित् भवति नरः। यः कालातीतः तस्य मृत्युः किं करिष्यति? ये मार्कण्डेय स्तुतिः वर्तते। ये मार्कण्डेय भवता स्मरते दिवाकर जी, किं मे मृत्युः करिष्यति? मृत्युंजय महादेव त्राहि मां शरणागतम्। मार्कण्डेय कृतं मृत्युंजय भगवता स्तुतिः किं मे मृत्युः करिष्यति इति प्रतिश्लोकान्ते किं मे मृत्युः करिष्यति। ये स्तवनेन और यद्वा योगाभ्यासेन कालवञ्चन योगस्य अभ्यासेन मृत्युजित् भवति। अर्थान्तरूहे समृत्युजित् अर्थात मृत्युजित् भट्टारकेन मृत्युंजय महादेवेन ऐक्यं प्राप्नोति। और अर्थ अस्य व्योत्पत्तिको अर्थः मृत्युजित् भवति, मृत्युं जयति। मृत्युंजयः स्वयं मृत्युंजयः भवति। अनेनैव तु योगेन लोकानुग्रहकाम्यया भवति मृत्युजित् योगी। अनेन योगेन, केन योगेन? कालवञ्चन योगेन। लोकानुग्रहकाम्यया। तत् परार्थं यदि इच्छेत् स्वयं तु मृत्युं तीर्त्वा अमृतत्वं प्राप्तवान्। यदि अन्येषाम् उपकारम् इच्छति, लोकानुग्रह काम्यया अनेनैव योगेन सर्वप्राणिषु मृत्युजित् भवति। यतो हि सर्वव्यापकः मृत्युजित् भगवान् सर्वव्यापकः।
स रोगी प्रवृत्तीनां देहेऽपि प्रविश्य तो स्वभावनाधारणेन तेषां हृदये स्थित्वा तानपि कालात् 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 पारं नेतुं तस्य सामर्थ्यं जायते। स्वतः तु कालातीतः, स्वतः तु अकालकलितः, किन्तु ये अन्येषां शरीरेऽपि ये जरादिग्रस्तानां व्याध्यादिग्रस्तानां सर्वप्राणिषु सर्वदा सर्वेषु प्राणिषु सः ते तान् कालात् परं पारं नेतुं फलं समर्थः जायते। एतद् ज्ञाननिष्ठः विश्वानुग्रह करणक्षमः यत्तु अत्राधिकारे परं ज्ञानं मुक्तम्। एतद् ज्ञाननिष्ठः तद् ज्ञानम् एष मृत्युञ्जयः ख्यातः शाश्वतो ध्रुवः तस्मात् परतरो नास्ति सत्यमेतद्वदाम्यहम्। एषः मृत्युञ्जयः ख्यातः भगवत्यै शाश्वतः। तत्र शाश्वत इत्यस्य अर्थः किञ्चित् विशेषे अर्थे शाश्वतं पदं प्रयुक्तं, तत् पुनरवलोकनीयं। परमः ध्रुवः अस्मात् परतरो नास्ति सत्यम् एतद् वदाम्यहम्। अस्मात् परतरः किमपि सत्यं नास्ति। शिष्याणाम् अत्रार्थे दृढ आश्वासो जायताम् इति आशयेन स्थूणानि खननन्यायेन यदि शिष्याः शिष्याणां बुद्ध्यादौ अस्य दृढः प्रत्ययः स्यात् इति आशयेन आदरार्थम् अस्य तत्र द्विरुक्तिः अत्र नास्ति। उक्तम् अर्थम् अत्युपादेयत्वात् पुनः पुनरादिशति। यत्परामृतरूपं तु त्रिविधं चोदितं मया तदभ्यासाद् भवेज्जन्तुरात्मनोऽथ परस्य वा। यत् त्रिविधं मया परामृतं रूपं प्रोक्तं, बीजत्रयात्मकं स्थूलसूक्ष्म परयोगात्मकं यद्वा आणवादि उपायात्मकं तदभ्यासाद् भवेज्जन्तुः आत्मनोऽथ परस्य वा। अमृतेश समो देवी मृत्युजित् नात्र संशयः। आत्मनः तदनन्तरं परेषां रोगी प्रवृत्तीनामपि अमृतेश समः अमृतस्य उतामृतत्वस्येषानो यद्वा अमृतेशः मृत्युजित् एव पर्यायः। अमृतेश समः भवति मृत्युजित् नात्र संशयः। अत्र अमृतेशः मृत्युजित् इति किञ्चित् पृथक् अर्थे स्वीकृतम्। किञ्चेवं मृत्युजिन्नाथः किं नाम मृत्युजिन्नाथः? येन प्रकारेण यत्र यत्रैव संस्मरेत् तेन तेनैव भावेन सयोगी कालजित् भवेत्। केवलं मृत्युजित् भावेनैव न, अन्येन अपि भावेन। यः यथा एनम् एव सिद्धान्तं यदि वैष्णवः औषधं जगतस्येतु सत्यधर्मा पराक्रमा देवी प्रसंगे अयम् आयुष्करो योगः प्रयोगः कल्पनोदितः इत्यादिवत्। यद्वा औषधिः मृत्युञ्जय इति स्थाने कस्यचित् अन्यस्य देवतायाः भावना क्रियते। किरन्तीमङ्गेभ्यः किरणनिकुरम्बा मधुरसम् इत्यादि ध्यानपूर्वकं येन प्रकारेण यत्र यत्रैव संस्मरेत् तेन तेनैव भावेन स योगी कालजित् भवेत्। यतो हि देशकालावस्था इत्यादि नियमः नास्ति। यथाभिमत ध्यानं वा मृत्युञ्जयस्य भगवता आणवेन शाक्तेन शाम्भवेन वा उपायेन येन भावेन स यत्र क्वापि स्वकीय स्वार्थं पदार्थं वा एवं भावनां ध्यानं वा कुर्यात् स तु साक्षात् कालजित् भवेत्। स्वयं कालं जयति और यदि परार्थम् अन्येषाम् उपकाराय कुर्यात् तमपि तस्यापि कालकक्षां निवारयेत्। ते लङ्घयन्ति नन्मन्मातरलङ्घनीया ब्रह्मादिभिः सुरवरैरपि कालकक्षा। यत्र यत्र स्थितो वापि येन येन व्रतेन वा येन येन च योगेन भावभेदेन सिद्ध्यति। अत्र केवलं अस्यैव
अस्यैव एनामेव पद्धतिम् अनुसरेत् इति आग्रहः नास्ति। केवलं सिद्धान्तः योगः एतादृशम् एव स्यात्। यं कमपि यत्र यत्र स्थितो वापि, यत्र स्थितः इति स्थानेन स्थाननिर्देशः, यद्वा यत्र यत्र स्थितो वापि, कुत्र स्थितो वापि कर्तुं शक्यते यत्र यत्र स्थितो वापि येन येन व्रतेन वा येन ये अन्यत् व्रतादिषु येन येन व्रतेन वा येन येन च योगेन भावभेदेन सिद्ध्यति। अत्र केवलम् अस्मिन् शास्त्रे प्रोक्तस्य एव अत्र आग्रहः नास्ति। यं कमपि यथाभिमतध्यानात् वा यच्च इदम् अमृतेष्णासाख्यं परं तत्त्वम् एकम् इति पराद्वय स्वतंत्र चित्तसतत्वम् अत एव बहुधा इत्येतत् स्वातन्त्र्यावभासितो भावी पटल वक्ष्यमाण अग्रे अग्रिमे पटले वक्ष्यति श्री सदाशिवत्वम्बो भैरवकुले ईश्वरादिरूपताया ख्यातं सिद्धिं ददाति व द्वैताद्वैतविमिश्रे वा एकवीरे यामले सर्वशास्त्र प्रकारेण सर्वसिद्धं भवेत्। अद्वैतं भवति भैरवम्, अद्वैतं भैरवतन्त्रम्, द्वैतं भवति सिद्धान्तः रौद्रः पाशुपत नकुली ये शिवभक्ता भवन्ति। भैरवतन्त्रे स्वात्मा भेदेन शिवः अभवन्ति। यस्मिन् कस्मिंश्चिदपि मार्गे स्थिते एकवीरे यामले तन्त्रे सर्वशास्त्रप्रकारेण सर्वदा मृत्युजित भट्टारकस्य एवं विधा ध्यानं भावना इत्यादिकं समावेशः सर्वत्र सिद्धिदं भवति, सिद्धिं सिद्ध्यति। परमाद्वैतरूपत्वाच्च नास्य अस्य नाथस्य नेत्रनाथस्य द्वैताद्वैतादि सर्वप्रकारक्रोडीकारित्वं न विरुध्यते। कश्चित् प्रसङ्गः आगतः अद्वैतं द्वैतप्रतियोगी द्वैतम् अद्वैतप्रतियोगी द्वैतं भवति, द्वैतप्रतियोगी वा अद्वैतं भवति। तत्र एवं प्राप्यते यत् द्वैतस्य एव अद्वैतप्रतियोगित्वम्। द्वैते सति अपि तत्र अद्वैते बाधा न भवति अद्वैतेन, यतोहि तत्र द्वैताद्वैत विवर्जितः परमाद्वैत इति मन्यते। यदि द्वैते सति अपि अद्वैते सति अपि द्वैत अद्वैतादि सर्वप्रकारक्रोडीकारत्वं कस्य परमाद्वैतस्य तन्न विरुध्यते। परमाद्वैतस्य परमाद्वैत रूपस्य भगवतः मृत्युजित भट्टारकस्य नेत्रनाथस्य वा द्वैतेपि अद्वैतेपि, यतोहि द्वैते सति एव अद्वैतम् अद्वैतः, अद्वैते सति एव द्वैतः अन्योन्य सापेक्षः भवति द्वैताद्वैतयोः। परमाद्वैते तु उभयोः द्वैताद्वैतयोर्मध्ये परमाद्वैत निश्चितं इति निश्चितम् इति एकविंशाधिकारे अद्वैतं कल्पनाहीनं चिद्घनम् इत्यादि तत्र अग्रे कीदृशः अद्वैतः न स्वीक्रियते तदग्रे वक्ष्यति। चिन्तारत्नं यथा लोके चिन्तार्थफलप्रदं तथैव मन्त्रराजस्तु चिन्तितार्थफलप्रदः। चिन्तारत्नं चिन्तामणिः यथा लोके चिन्तितार्थं फलं प्रयच्छति तथैव मन्त्रराजः अर्थात् यत्र्यक्षरः परम मृत्युजित भट्टारकस्य मन्त्रः किं प्रयच्छति, चिन्तितम् अर्थं प्रयच्छति। मंत्राणां सप्तकोटीनाम् आलयः परमो बलि, भावहीनास्तु ये मंत्रा शक्तिहीनास्तु कीलिताः, वर्णमात्रा विहीनास्तु गुरुवागम विवर्जिता, भ्रष्टाम्नाय विहीना ये आगमोज्जित विघ्निताः, न सिद्ध्यन्ति यदा देवी जप्ता इष्टा सहस्रशः, असिद्धा रिपवो ये च सर्वांश विवर्जिता, आद्यन्त संपुटेनैव स्याद्यरणेन तु रोधिता, मंत्रेणानेन देविषि अमृतेशेन जीविता। ये कीलिताः भ्रष्टाः पीडिताः इत्यादि
दोषोपेता मंत्राः सन्ति, यदि ते मंत्राः अमृतेश बीजेन संपुटिता, तस्य पूर्वं यदि अमृतेश बीजं कश्चित् प्रयुञ्जीत, अमृतेश बीजं और अन्ते विपरीतं भवति, संपुटितम्। अनेन मंत्रेण यदि संपुटितं जप्यते तो मंत्रस्य दोषाः नश्यन्ति और मंत्रस्य संजीवनं भवति। सिद्ध्यन्ति प्रयत्नेन जप्ता इष्टान् संशयाः, ध्याता सर्वप्रदा देवी भवन्ति नवचो नृतम्। तो ये उत्तमाधिकारिणां कृते तु प्रोक्तं, ते मृत्युंजय भट्टारकस्य समावेशम् इच्छन्ति, समापत्तिम् इच्छन्ति। ये किञ्चित् ये किं भवति एषणारूषिताः, तेषां कृते अन्यत् उपायान्तरः सरलतरा उपायाः सन्ति। मंत्र आणवादि उपायाः, आणवादि उपाये मंत्रस्य उच्चारण इत्यादि विधौ यत्र मंत्राः भ्रष्टाः सन्ति, दुष्टाः सन्ति, तेपि यदि मृत्युंजयेन कीलिता, मृत्युंजयेन अचात्र एतेषां भावहीनाः अज्ञातवीर्या, शक्तिहीना सांजना, सांजना मलोपेता, कीलिताः व्यत्यस्तवर्णपदाः, गुरुवाम्नाय वर्जिता, शिष्यैः स्वयमेव पुस्तकात् गृहीता, भ्रष्टाम्नाया भ्रष्टाम्नाय स्वयमेव पाठं स्वयमेव जपः, भ्रष्टाम्नायाः गुरु परंपरातः चतुर्षु आम्नायेषु पूर्व पश्चिम उत्तर दक्षिण ऊर्ध्वाम्नाय अधराम्नाय इत्यादिषु असम्मिलिताः ते भ्रष्टाम्नायाः अज्ञात संहितोत्थान, ये कुतस्मात् प्राप्तम् इति यस्य मंत्रस्य विषये निर्णयितुं न शक्यते, तत एव विनष्टा, अत एव विनष्टाः। आगमोज्झितैः विघ्निता, आगमोज्झितैर्विघ्निता, ये आगमात् विनिसृताः सन्ति, आगमेऽपि अनधिकृताः, तेभ्यः विघ्निता। इतः परं यः कश्चित् एनं मन्त्रं जपेत् तस्य सिद्धिः न भवेत् इति येन शब्दाः। नित्यं क्षुद्रसिद्धि विनियोगेन विघ्ना विभूता कृता, क्षुद्रसिद्धयाः मारणं मोहनं वश्यं स्तम्भनम् उच्चाटनं विद्वेषणम् इत्यादिषु प्रयुक्ताः ते विघ्ना विभूता। अत्र एतेषां विघ्ना विभूता के क्षुद्र सिद्धि विनियोगेन विघ्ना विभूता कृता। असिद्धा रिपवो ये नामाक्षरान् मंत्राक्षरं मातृकाक्रमेण अंगुली पर्व चतुष्टये पुनः पुनरावर्तनया गण्यमानं यदि प्रथमं पर्व स्पृशति तदा सिद्धं भवति। यथा बाह्ये अस्माकं कूर्मपृष्ठे भवति, कूर्मपृष्ठं निर्माय तस्मिन् कोष्टकं दत्वा मंत्रस्य अक्षरम् और साधकस्य अक्षराणां तत्र सम्यक् समन्वयः भवति तर्हि मित्रः, नो चेत् अरिः रिपुः, नो चेत् उदासीनः। तो अत्र मातृकाक्रमेण अंगुलिपर्वचतुष्टये चतुष्टये पुनः पुनरावर्तनया गण्यमानं यदि प्रथमं पर्व स्पृशति तदा सिद्धं भवति, यदा द्वितीयं पर्व स्पृशति तदा असिद्धं भवति। और साध्यं तदुच्यते यदि तृतीयं पर्व स्पृशति तदा सुसिद्धं भवति, चतुर्थं पर्व स्पृशति तदा विरुच्यते। सर्वे अंशका भाव स्वभाव पुष्पपाताख्याः, ये सर्वेपि अंशकाः भाव स्वभाव पुष्पपाताख्या, ये अंशकाः मंत्रस्य एवं आदि श्री स्वच्छन्दादिर्ज्ञेयम्, स्वच्छन्द तत्र लिखितम् अस्ति अस्माभिः। एतत् एकवारं पठितं किन्तु इदानीं यथावत् न स्फुरति। मंत्राणां सिद्धि असिद्धि और साध्य विरुद्ध अंश, सर्वे अंशका भाव स्वभाव पुष्पपात इत्यादि अंशकाः तत् स्वच्छंद तंत्रे अस्य विस्तारः वर्तते। एवं ईदृशापि मंत्राः, अर्थात सर्वविधाः दुष्टा विरुद्धा वा मंत्राः नेत्रनाथ संपुटीकारेण, एतेषां मंत्राणां नेत्रनाथेन यदि संपुटः क्रियते
नेत्रनाथ प्रणवः, जूम अमृतबीजः और जूम सह सः। तदनन्तरं कश्चित् मन्त्रम् उक्त्वा तदनन्तरं यत्कमपि मन्त्रम् उक्त्वा तदनन्तरं सः विपरीतं ओम इति सम्पुटीकृत्वा सर्वसिद्धिप्रदा भवन्ति। मन्त्राणाम् एतानि सर्वेपि दोषाः नश्यन्ते। न संशयः इति न वचो अनृतम् इति चोक्त्या अनाश्वस्तानामपि आश्वासं रोहयति उपसंहरति इति सर्वं समाख्यातम् रहस्यं परमं प्रिये। एत् प्रथमाधिकारे यत् परमं रहस्यं प्रश्नितं तदिति उक्तदृशा सर्वं समाख्यातम् इति शिवम् अष्टमाधिकारः। नवमे अधिकारे किम् अस्ति? अथ अधिकारी संगतिं कुर्वती श्रीदेवी उच्यते। तदनन्तरं नवमे अधिकारे सर्वविधानाम् आगमानां सिद्धान्तानां वामदक्षिणसौरवैदिक इत्यादीनां आचारः तत्सर्वम् अग्रिमे मीमांस्यते। तत् श्वः द्रक्ष्यामः। ओम धवलनलिनराजतचन्द्रमध्ये निषण्णं करदतु वरपाशं साभयं साङ्कुशं च अमृतवपुषमिन्दुक्षीरवर्णं त्रिनेत्रं प्रणमत सुरवन्द्यं मंशुसंवादयन्तं गरदमृतरसार्द्रं चन्द्रवग्न्यर्गनेत्रं स्वकरकलितमुद्रावेदपाशाक्षमालां स्फटिकरजतमुक्ता गौरमीशं नमामि। श्री जी नारायण प्रणम्यन्ते स्म। चन्द्रमाभागा तस्य संशोधनं भवति किम्? संशोधनं करिष्यामि शीघ्रमेव। केचन एकस्तु तत्र यद् अहरगणः आनीतः तेन सर्वाण्यपि तत्त्वानि यथाक्रमेण लभ्यन्ते। तस्य संख्यायां वृद्धि तु वर्तते, परन्तु तेन अहरगणेन अष्टाङ्गस्य किमपि तत्त्वम् आनीयते तत् समीचीनतया लभ्यते। अहरगणं नाम यथा गतकलिः दिनं भवति, गतकलि वर्षाणि भवन्ति। एकवारं पुनः गतकलिः कति सन्ति? तं पञ्चषष्टि-300 तस्य गुणनं कृत्वा तद् गुणितं 16,00,000 एव भवति। यद्दिनं कलिरायातः कलेः तद्दिनम् आरभ्य अत्यावधिकः कति दिनानि व्यतीतानि इत्यस्य गणना क्रियते। तस्य नाम अहरगणम्। जी एकस्मिन् पार्श्वे तन्त्रराजागमः वर्तते, तन्त्रराजतन्त्रम्। अपरः शारदातिलके जी श्रीविद्यानगरे कल्यब्दं कलेः आगमनात् अद्यपर्यन्तं कति दिनानि व्यतीतानि इत्यस्य गणना क्रियते। तत्तु लक्षपरिमितम् एव। 16,69,000 और 60 दिनपरिमितं भवति।
ये भवता कश्चित् ग्रन्थः परामृष्टः यद्वा स्वमनसा एव कृतम्? मनसः तु न कृतम् अपितु तेन सूत्रेण। देखो जी, अत्र भवति नित्या कलङ्कः। अत्र यद् वर्षमानं गृहीतं तस्मिन् वर्षमाने 8 फलानि अधिकानि। अच्छा अच्छा। प्रतिवर्षम् 8 फलानि अधिकानि। तेन तत्र वर्तमानदिनस्य सुसिद्धिर्न भवति। तत्र सैकनिरेककरणस्य सिद्धान्तज्योतिषे सर्वत्र सर्वैराचार्यैः आज्ञा प्रदत्ता। यदि गतकलिः कति सन्ति? 8। गतकलिः 5,000 कति वर्तते? कति सन्ति? 5,090। 5,000 एकविंशोत्तरशतम्। 5,021 शतम्। शतोत्तर। ये आङ्ग्लभाषायां कति भवति? 5121 5121। अस्मिन् यदि प्रतिदिनं कश्चित् वृद्धिर्भवति तच्च शोधितुं शक्यते। जी। किन्तु 360 सर लोग नहीं दिया। ये लोग 360 दिन 365 जो गणना है वो क्रम नहीं होगा इनका दिन का। अच्छा। हाँ, ये मतलब 365 दिन ऐसे लिया। अच्छा ऐसा कर किया अपि गणना इत्यनेन कति दिवसानि भवन्ति? गतकलिः एकवारं पुनः उच्यताम्। फरवरी 5। अच्छा अच्छा, श्रूयताम्। कति? 5,000 5,000 एकविंशोत्तरशतम् अद्य 1,000। यदि अत्र केवलं वर्षाणां 18,000 18,00,000 68 68,68,000 68,000 भवन्ति। ये गणना एवं प्राप्यते। गतकलिदिवसानि कति सन्ति? गतकलिः 5,000 भवति 18,00,000। ये 18,69,165 18,69,165। हाँ, ये जो है पिछले साल का, इस साल का माने एक और लेना पड़ेगा। हाँ।
नहीं, 1 साल अभी और लेना पड़ेगा। तो एनमेव तत्र स्थाप्यताम्। अभी इस साल का लेंगे तो ललिता जयंती आरभ्य माघ शुक्ल माघ पंचमी माघ पूर्णिमा आरभ्य किन्तु अष्टादश एव भवति। 88 लक्षं न भवति। अष्टादश अष्टादश लक्षं भवति। 18 लक्षं लक्षमेव भवति। 18 लक्षाणि एव अभिप्रेतं। तो एकवारं पुनः अस्य परामृश्यते इति पञ्चाङ्गे अत्र दक्षिणभारते पञ्चाङ्गे वर्तते। गतकलि दिनानि तत्र लिखितानि किल? दिनानि न लिखितानि, वर्षमेव वर्तते। गतकलि वर्षाणि गतकलवर्षाणि इति दिनानि भविष्यन्ति। तत् 65 365 इत्यनेन गुणितं। कालस्य स्वरूपादिकथनम्। तो एवं क्रियते। ये बहुतां मते अत्र
नाथवासरः किं भविष्यति? अद्य अद्य आहरगणः किम्? अद्य आहरगणं किं भवति? षोडश। इदानीं मया पार्श्वे नास्ति। अच्छा, अन्तिमः किमस्ति? अन्तिमः षोडशसहस्र, 16 लक्ष। केवलम् अन्तिमं विभज्य यदि अंतिमं नव संख्यया विभज्य यदि यद्वा पंच इत्यनेन विभज्य यत् शेषः भवति तस्मिन् एकम् अधिकं संयुज्य यत् प्राप्यते तस्य तत् किम् उदयघटिका भवति न वा इति परीक्षताम्। जी। यदि उदयघटिका भवति, उदयघटिका यत् अस्माभिः लिखितं तदेव भवति, तथा एव भवति, तर्हि तु भवतां मतमपि किन्तु इति संख्या न भवति न। अच्छा, एकः ये मतान्तरे केषाञ्चित् मते भगवतः परशुरामस्यापि एवं कालवान् वर्तते। परशुरामकल्पसूत्रे कालमानं वर्तते। परशुरामकल्पसूत्रं परशुरामकल्पसूत्रग्रन्थः मिलति न वा? मम पार्श्वे अस्ति। परशुरामकल्पसूत्रः इदानीं बहुधा संस्थाने गम्यते। गम्यते प्रतिदिनं। परशुरामकल्पसूत्रं मम पार्श्वे अस्ति। अरे दूध वाली तो नहीं मिठाई का कोई चीज तुम्हारा अपने फ्रिज में नहीं खराब ही हो जाती है। नहीं तो दूध में फ्रिज में रखने फ्रिज में नहीं होती का इसको मेरे को तो लगता है इसको कढ़ाई में ना इसका आगे का हलवा बनाओ क्या वो है ये अबे तो फ्रिज में ठीक है अस्मिन् धनप्रति परिशिष्टे भविष्यति। सूत्रे एवं विवश
देखो ना कौन सा आपके पैसे हैं तो देखो अरे काले वाले नहीं डालेंगे पैसे अस्मिन् अस्ति। श्वः जी श्रीविद्यार्णवे अनुसन्धीयते। जी श्रीविद्यार्णवरीत्या अस्माकं समीचीनं भविष्यति। अस्मिन् षष्टिसंवत्सरात्मकं चक्रं प्रतिपादितं। कुत्र कस्मिन्? परन्तु ये भवतां षष्टिसंवत्सरात्मकं चक्रं कुत्र वर्तते? परशुराम कल्पसूत्रे? परशुराम कल्पसूत्रे नहीं से ये त्रिविद्या रत्नाकरे। देवी मानानि मया भवद्भिः यद् प्रदत्तं दत्तानि तत्र षष्टिसंवत्सरात्मकस्य चक्रस्य वार्ता अस्ति। यद्यपि स्पष्टतया न वर्तते परन्तु तयैव विधिना अत्र लिखिता वर्तते। परन्तु संवत्सरस्तु गुरोः गतिः कारणवशात् भवति। परन्तु गुरु यदा नीचासन्नो भवति तदा कस्यचित् संवत्सरस्य लोपोऽपि भवति। संवत्सरे लोपः भवति। ये खरमासः तर्हि एव भवति किम्? खरमासेऽपि किञ्चित् न्यूनातिरेकं भवति। जी। और वर्षमानस्य अत्र यद् वर्षमानं प्रदत्तं तत्र 8 फलानि अधिकानि। प्रतिवर्षम् 8 फलानि विशोध्यते तदा अर्गणः समीचीनं भविष्यति। अच्छा श्रूयतां। जी। कथयति उदाहरणम् अवलोक्यताम्। जी। 17 जुलाई 55तमे वर्षे जी। व्यवगत वत्सरमण्डलानि 83। अत्र यत् 4,980। अच्छा, अत्र मण्डलानि गृहीतानि तत्तु षष्टिसंवत्सरात्मकम् एव। अच्छा जी। ततः गणितेन इदम् इहापि अवगम्यते। तद्दिनम् 88 लक्ष जी। 4 सहस्र 40 अधिक 8 संख्या अहर्गणानां भवति। जी। तत् यदि अस्माभिः वारः अनुसन्धीयते तो तं सप्तेन भुक्त्वा सप्तसङ्ख्यया जी। यदवशिष्यते तस्मिन् एकम् अधिकं युज्य उदयघटिका भवति। जी। यथा अद्य किं भवति? अद्य रविवासरः। नहीं, अद्य यदि ये तो साधारणं मानं वर्तते। अस्मिन् मते अपि 88 सहस्रं
88 भवति। जी तो अर्थात 17 जुलाई 55तमे वर्षे किमासीत् 88,40,000 और 40 अधिक 800 अहर्गणम् आसीत्। जी तो अस्मिन् दिने तद्दिनं तिथि किं घटिकोदयः तिथिः नाथवासरः तत्त्वदिनं तत्सर्वं समीचीनं भवति। जी एवमेव यद्यपि अहर्गणस्य तु न भवति, ये गजाब्धि इति प्रमादपाठः गताब्धि भविष्यति। गजाब्धि इति स्थाने गताब्धि। गताब्धिः यथा अद्य वासरः किं मार्च 200 अद्य 2021 वर्षे कति भविष्यति गताब्धि कलि इत्यस्य अस्माभिः दिवाकर महाभागा जी स्वामी अस्माभिः ये क्रमः यथावत् आसाद्यते। जी ये अहर्गणस्य क्रमः जी यथावत् आसाद्यते। गतकलिशुद्धदिने अस्मिन् आपते बाणे अये चतय पूर्वाः घटिकाशेषेण गता। ये भवता अधीतं किम्? अधीतं। गतकलिशुद्धदिने अस्मिन् आपते बाणैः अये चतय पूर्वा घटिकाशेषेण गता 50 दश ये च मात्रिका स्युः। रत्नैराप्ते अस्मिन् गतकलिशुद्धदिने भवन्ति शेषेण। यदि गतकलिशुद्धदिनं जी जी गतकलिशुद्धदिनम् अस्माभिः यथावत् आसाद्यते। जी 88 संख्या तत् बहु भवति। एकस्मिन् मते जी तेषाम् आरम्भः वर्षारम्भः भवति भवतः यद्दिनं भवतः परशुरामेण ये निर्मितं जी तदानीम् आरभ्य तत् अस्माकं तस्याः कालमानस्य तस्य कालमानस्य अत्र प्रचलनं नास्ति। जी यद्यपि अहर्गणस्य नित्यसङ्कल्पे अस्य उल्लेखः न क्रियते, जी तथापि अहर्गणे सति प्रमादे पुनः उदयघटिका तिथिवार इत्यादीनां नाथवासरादीनां गणना स्पष्टतरा भवति, शुद्धतराः भवितुं शक्नोति। मम मते तु एनमेव क्रमः यत् 18 लक्ष पूर्वं भवति तमेव। यद्वा इमे कृष्णन् महाभागः भवान् ज्योतिषं जानाति? किञ्चित्। अच्छा तत्र कश्चित् अहर्गणानाम् अत्र अहर्गणानां यथावत् भवति 88,69,000 कतिचित्
दिनं यावत् यथावत् स्यात्। 88 आरभ्य अच्छा। गणना तो हाँ जी 3102 कली ईसा पूर्व है और हाँ जी प्लस 2000 that 21 that we have to order. So that is a गणना of Kali Yuga. So तत् कलि शुद्ध दिनं शुद्ध दिनं यत् कलि शुद्ध दिनं कति भवन्ति इति एतेषां मते प्रतिदिनं कतिचित् फलानां तत्र वृद्धिर्भवति प्रतिदिनं भवति यद्वा तत् अग्रे तत्र वृद्धिर्भवति प्रतिदिनं यदा प्रतिदिनं तावत् फलानि एव युज्यानि किन्तु वृद्धिर्भवति न प्रतिदिनं तत् अधिकं भवति अधिकं भवति तत्रापि एकस्मिन् मासे कतिचित् कानिचित् एव दिनानि भविष्यन्ति अधिकानि किन्तु मते एकः शोधनं अर्गणानां पुनः शोधनं भविष्यति और केषाञ्चित् क्रमं परीक्षा यत् एनं पञ्च इत्यनेन सप्तभिः नव इत्यनेन उक्त्वा अवशेषे एकम् अधिकं संयोज्य तद्दिनं नाथवासराः घटिकोदयाः इत्यादि निष्पद्यते नव नारायण हाँ जी कृष्णन जी चाहिए अरे इनके मस्तिष्क में ये आ गया है कि ये क्या दरअसल क्या है चाहिए है कि जो इस विधि से लाते हैं ना हाँ उसमें ये चीजें जो देव्यष्टांग की चीजें हैं ये सम्यक प्रकार से नहीं मिलती ठीक है ना उसमें अंतर नहीं मिलता है जी हाँ बस अंतर तो आएगा आएगा तो कारण ये है कि हर वर्ष 8 पल का फर्क है लगभग 3 मिनट का समझो आप तो ये जो है ना बढ़ते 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 बहुत बढ़ जाता है हाँ बढ़ जाएगा अब इसमें जो है ना बीज संस्कार की आवश्यकता है ताकि दृष्टि उपलब्ध और गणितोपलब्ध उन दोनों में ऐक्यता स्थापित हो जाए तो अब गणित से तो कुछ और आ रहा है परंतु जो प्रतिदिन का हम गणना कर रहे हैं उससे कुछ और आ रहा है ठीक है ना तो ये इस दूरी को पटाने के लिए बीज संस्कार की आवश्यकता है बिना बीज संस्कार के ये सारी चीजें एज इट इज नहीं आ सकती क्योंकि उसमें जो है जिस विधि से ये अर्गण का साधन है ना ये एक्चुअल नहीं आता अच्छा फिर इसमें जो लिया गया है ना ये लिया गया है व्यक्तिगत मंडल जो है वास्तव में मैंने इसको खोजा अपने तौर पे कैलकुलेशन के तौर पे ये जो है ना 60 संवत्सरों के चक्कर के रूप में मुझे प्रतीत होते हैं जबकि 60 संवत्सर जो है क्रमशः होते नहीं जब बृहस्पति नीच में आता है तो 12 वर्ष के पश्चात 1 वर्ष बीच में से लुप्त हो जाता है 1 संवत्सर लगभग 1 या 2 ठीक है ना नीचासन गुरु नीचासन है वही है चलो अभी 12 वर्ष इसीलिए वो कमरे में हम लोग 12 वर्ष है कि 13 वर्ष है कि जो है वो अब ये जो है 11.5 ऐसा सब भी है जब एक संख्या बृहस्पति की गणना में 60 वर्षों में जो बृहस्पति के 5 भगन हो गए 12 वर्ष का 1 भगन 12 वर्ष भगन तो अगर 5 संवत्सर भी लुप्त हो जाते हैं क्योंकि होते हैं अब ये नहीं तो अगला लुप्त हो जाएगा ठीक है ना वो आएगा ही नहीं तीसरे पे चले जाएंगे हम बीच में से एक को छोड़ के तो वो सारी की सारी गणना जो है ना इससे बिल्कुल गड़बड़ हो गई ये सूत्र जो है वास्तव में
ये चलाऊ सूत्र है ये। ये तो यहाँ का चलाओ। हाँ, और वैसे भी जो है सिद्धांत ज्योतिष में मैंने तो इसको फिर अपने हिसाब से किया था। मैंने जो ये जो व्यपगत संवत्सर मंडल है वो 83 थे वो उन्होंने दिए हुए। अब उसके बाद बीतते हैं 66 वर्ष। मैंने 66 वर्ष जोड़कर जो बनता है वो एक्चुअल नहीं आता, उसमें ये 84 हो जाएंगे व्यपगत वत्सर मंडल, ठीक है ना। और फिर उसके बाद छठा आना चाहिए, छठा नहीं आता, संवत्सर छठा आना चाहिए ना, वो नहीं आता। तो क्यों नहीं आता? क्योंकि बीच में से गोल हो गए हैं अनेक, नहीं तो नेगेटिव जाता। तो इसके ऊपर बड़ा चिंतन मनन किया है। फिर मैंने क्या किया, इसको दरअसल जो 66 वर्ष जो थे उसको मैंने 66 मंडल मान लिया। अच्छा। और फिर उसके साथ जब मैंने इसकी वो की पूरी की पूरी गणना, तो ये परिणाम उस पर सही आया। अच्छा। तो हमारा भार भी मिल गया और आदमी के जितने भी ये घटिकोदय हैं, नक्षत्र के जो भी आते हैं इसमें योग वगैरह, वो सारे के सारे A to Z सही सिद्ध मिलते हैं। अच्छा, ठीक है ना। पर अब चलो, अगर इनको नहीं समझ में बात, स्वामी जी जो है ना, इसको लगता है कि ये होना ही कलयुग से चाहिए। अब ये जरूरी नहीं है कि कलयुग से ही हो, वो तो कहीं से भी हो सकता है, आगे पीछे से। नहीं, वही तो भी अर्गन होता है। और अभीष्ट शक्ति से भी अर्गन लिया जाता है, और उससे भी लिया जाता है। क्या नाम, कलयुग से भी लिया जाता है। तो वो बात ठीक है, परंतु फिर ये परिणाम हमारे सही नहीं मिलते, नहीं मिलेगा। हाँ, क्योंकि हम लोग को जो यहाँ का जो वर्ष की गणना है वो हिंदू रीति के हिसाब से तो है नहीं, वो आंग्ल पद्धति पे है। तो उसमें जो है आपको गड़बड़ जरूर आएगा, क्योंकि वो न्यूनातिरिक्त मास वैसे तो वो सब लेना पड़ेगा ना आपको। अब जब दिनमान लेंगे तो जैसे अब 60 घड़ी अगर ले रहे हैं तो पूरा 60 घड़ी एक दिन होगा, ऐसा कोई जरूरी नहीं है। है कि नहीं? बिल्कुल। सही है, सही बोल रहे हैं ना। हाँ, कभी कभी तिथि क्षय जो भी है आपका है, कोई कभी वृद्धि हो जाती है, कभी क्षय होता है, तो बड़ा चीजें हैं उसमें। वो सब करना तो होती है नहीं। अभी तो जो है क्या होता है, पूरा जैसे अभी हमने बताया ना सीधा सिद्धांत, 3100 दूसरे वर्ष में हमारा ये ईसा संवत्सर शुरू हुआ। 3102 प्लस 2021 है ना, अभी जोड़ लीजिए, उतना कलयुग चला गया। बस यही यहाँ के लोगों का सिद्धांत है। समझ में? वो नहीं है कि जो 4 लाख वाला जो हम लोग बताए थे उसमें इतना दिन हो सकता है, ज्यादा दिन भी चला गया हो। अब इसमें जो है ना, ये तो सिद्धांत ज्योतिष भी कहता है भाई, सही का निरेक किया जा सकता है। अथैव मेवाल दिवागणे की सैकम निरेकम च तदाव मात्रम तथा निवासस्य तिथिर गृहीत्वा लघु दिनौघ सुध्या प्रसाद। कि अगर जो हमारा लगन है, अगर उसमें वार नहीं मिल रहा है, तो एक जोड़ने से या एक घटाने से अगर वार आता है तो वैसा करें। अच्छा। हाँ, इसी प्रकार स्पष्टो दिमासा पतितो लब्धो यदा यदा वा पतितो लब्धा सेके निरेकी क्रमशो दिमासे तदा दिनौघ सुधिया प्रसाद्य। अगर स्पष्ट दिमास गणित से पढ़ रहा है, परंतु वो स्पष्ट मान से नहीं पढ़ रहा, मध्यम मान से तो पढ़ रहा है, स्पष्ट मान में नहीं आ रहा, ठीक है ना। तो कहते हैं गणित से मध्यम मान से पढ़ता हुआ भी उसको ना लें, ग्रहण न करें। तो अगर मध्यम मान से नहीं पढ़ रहा परंतु स्पष्ट मान से पढ़ रहा है, तो ना पढ़ते हुए भी उसको ग्रहण करें, उसमें एक जोड़ दें, एक रखें या एक जोड़ें। तो दिमाग जो है वो 30 दिन का होगा, 30 दिन होगा, तो वहाँ 30 दिन भी जोड़े घटाए जाते हैं, कहने का मतलब है नहीं। ताकि परंतु ये है कि आर्गन की शर्त ये है कि वो बार होना चाहिए। जो बार आज है, अगर वो तुम्हारी उससे ठीक आता है तो ठीक है। ठीक है। अच्छा।
हाँ, पर चलो अभी ये एक बारी और इसको वो करते हैं। नहीं तो अच्छा, आपने बहुत रिसर्च किया है। हाँ, अच्छा, है। नहीं रिसर्च, आपने बहुत अच्छा रिसर्च किया है हाँ, मैंने महाराज इसमें ज्यादा नहीं तो कोई 1 महीना लगाया है मैंने पूरा, क्योंकि इतना इस संकट इतना को इतना बताने पता में। कि इतना जो है वो सब डीप में कौन जाते हैं आजकल। हाँ हाँ, तब जाके ये वो बना आई। बहुत डीप किया आपने। अब हमने ये पकड़ लिया तो पकड़ लिया। अब इसके अनुसार जो है, इस जो हमने लिया है ना, बस वो इसके वही अनुसार वही हम अंतर दीजिए। नहीं है। नहीं, हैं? वही दीजिए जो आपने बनाया है ना, वही दीजिए, वो ठीक है। वो नहीं नहीं, अब ये इनको चढ़ गया है माइंड में। नहीं नहीं नहीं, वो कल ठीक हो जाएगा। आप मत करिए उसको, उसको कैसे, क्योंकि जो ठीक है उसी को करना चाहिए ना। आप हाँ, समझ रहे हैं कि नहीं? तो अब ये तो जो चीज करे ना देखिए, केवल मंत्र ये चीज जो है कलयुग हमारा के और बीच। आपका दिया हुआ तो है नहीं। ये जो कोई हाँ सिद्धांत है, कुछ बना है, कुछ लगा है कि नहीं? तो उसी सिद्धांत के हिसाब से चलेगा ना। हाँ, अभी बीज हमारे संस्कार की पास तो चर्चा है ना चर्चा है, हो जाएगा। भाई। गणित उपलब्ध और दृष्टि उपलब्ध में अगर भेद है, हाँ तो जो भेद आ रहा है उसको आप बीज संस्कार दे दें ग्रहों में। हाँ। ये भी तो कहा गया है। हम्म, परंतु होना चाहिए त्रिगणित एक का। हाँ, दृष्टि उपलब्ध और गणितोपलब्ध में एकता होनी चाहिए। होना चाहिए। हाँ, ऐसा नहीं कि गणित से तो कहीं और आता हाँ, है, हाँ, परंतु हाँ, प्रत्यक्ष दृष्टि से कहीं और ही दिखाई देता है। तो वो भेद नहीं होना चाहिए। हाँ, बस सही है। अब मैंने भी ये, क्योंकि इसमें तो 8 हम्म, पल का तो प्रतिवर्ष हो रहा है ना, जिस प्रकार, क्योंकि इन्होंने लिया है सावन मान। हम्म, वर्ष का जो मान लिया है इन्होंने सावनात्मक लिया है। अच्छा अच्छा। 365 दिन 15 घटी, 31 हम्म, पल 15 पल। हाँ, 15 घंटे ऐसा सब है, हाँ। अब इसमें जो है ये वास्तव में हम्म, आज जो है वो, जैसे ये 365 के बाद 15 घटी है ना, हम्म, और उसके बाद 31 पल बताए हैं इन्होंने। ये 31 ना हो के ये 23-24 ही है। अच्छा अच्छा। हाँ, जो अब आता है आज की डेट में। हम्म, तो ये जो 7-8 पल बढ़ रहे हैं प्रतिवर्ष, हाँ, उससे तो अंतर पड़ रहा है। पड़ेगा। हाँ, ठीक है। वो भी अंतर पड़ेगा। और दूसरे ये है कि जो यहाँ वत्सर मंडल जो बात हाँ, की है, वो हाँ, संवत्सर की आधार पे है। हम्म, अब वो संवत्सर जो है हम्म, 60 होते हैं, वो 60 के 60 नहीं होते पूरे, हम्म, उसमें लुप्त हो जाता है। हाँ, ये है सर। बस सही है। अब क्या करें। पर जब स्वामी जी पड़ेगा को तो चाहिए कुछ कलयुग के उसी बिंदु से जहाँ से कलयुग की चर्चा की गई। चर्चा की गई है ऐसे। होता ये क्या है, मैं संतोष बताया आपको। मैं तो मेरे है। मेरे मेरे पास जो ये देखने के लिए आते हैं, क्या कहते हाँ, हैं, जातक वगैरह, कुंडली वगैरह हाँ, देखने आते हैं हमारे, तो सबके मैं देखता हूँ। तो उसमें होता है कि अभी जो आजकल जो पंचांग गणना सब लिखे रहते हैं, कम से हाँ, कम जब विश्वामित्र जी ने जब एक कहा है ना, पहले कहाँ से शुरू होता, अग्निर्न पात कृतिका वेद में है। उसके बाद अभी अश्विनी नक्षत्र में हम लोग आ गए, 3400 साल पहले कोई भी था। तो अभी उसको भी पीछे हम लोग ले ही नहीं रहे। और इसलिए हाँ, अपने फलाफल निर्देश में क्या होगा, जैसे अभी आज आज आप समझिए, रेवती नक्षत्र को चली आई, ये क्या कहते हैं, उत्तर पृष्ठवदा नक्षत्र समझिए। ठीक है। हो सकता है कि जब रेवती वगैरह आएगा, वो थोड़ा सा पहले ही आ जाए। हाँ, हाँ, वो तो जितना और वो है जो नाइट है ना। वो जो है वो पीछे घूम के आएगा। वो जो अंश हाँ, जो होगा, वो 2-4 डिग्री जो है पीछे आ जाएगा वो। तो हाँ, क्या होगा, हाँ, जब अंश में जब वो होगा, उसका रेवती नक्षत्र है, वो पूर्व पृष्ठ उत्तर पृष्ठवदा नक्षत्र नहीं आएगा। उस हिसाब से हाँ, हाँ, गणना वो करनी तो पड़ेगी। लेकिन होता है क्या है, उसको के लोग मानते नहीं, वो तो पता नहीं कौन सा सेट करके बस ऐसे ही गया। ठीक है, चल रहा है, ठीक है। लेकिन जब फलाफल निर्देश में जब हम लोग उसमें बैठाते हैं, तब कहीं ना कहीं वो थोड़ा सा 40% 50% सही बैठ जाता है। अगर उसको अगर हम न लें, मतलब हमारे फलित ज्योतिष में, तब क्या होगा कि हम इसी के हिसाब से फल बोलते रहेंगे। तो उसमें थोड़ा सा फर्क पड़ता है। ये भी मैंने नोटिस किया है। लेकिन मैं इसको सिद्ध नहीं कर पाऊंगा। हाँ, समझ आएगा, हाँ। ये बात है। हाँ, ये मैं सिद्ध नहीं कर पाऊंगा, क्योंकि मैं बड़े बहुत वो क्या कहते हैं, उसको क्या ट्रिग्नोमेट्री जिसको कहते हैं ना, कुछ इस प्रकार ले कुछ करने की सोच रहे थे, लेकिन अब मैंने छोड़ दिया उसको। दिमाग लगा।
हम्म। चलो, ठीक है, नमस्कार। मैं देखता हूँ एक बारी और प्रयत्न करके। नहीं ठीक, आपने बहुत अच्छा, बहुत अच्छी तरह आपने किया, बात सही। हाँ, लेकिन पर अब चलो वही रख देंगे। अब ये वो तो हो जैसे सकता जैसे है लोग, कि जैसे जैसे हम कर लेंगे जैसे चल रही आगे दुनिया में। वैसी चलेगी ना। हाँ। हरगण के अनुसार नहीं होगा। हाँ। अभी तो हरगण के अनुसार है जो भी है। हाँ। फिर जो है वो हरगण के अनुसार नहीं हो पाएगा अगर ना मिले। हाँ, अगर चलो 2-4 ऊपर नीचे करने से अगर मिल जाता है तो देख लीजिएगा बस, तो मैं वो बता कर लेता लीजिए हूँ। बस, ये है बस, और बस उसके बाद निर्णय जो हो। ओके, ठीक है। ठीक है, नमस्कार नमस्कार। श्री राम। हाँ।